नमः श्रीमद्भगवद्गीता अथ पंचम कर्म सन्यास योग अर्जुन उवाच सन्यास कर्मण कृष्ण पुनर्योगे एक तोरे तन्मे ब्रूहि सुनिश्चित श्रीभगवान्वाच सन्न्यासकर्मयोगश्च कर्मयोगश्च तयोस्तु कर्म सन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयस नित्यसन्न्यासी यो नेष्टिन साम्प्रति निर्द्वन्द्वो हि महाबाहो सुखं प्रमुच्यते सांख्ययोगौ योगौ प्रवदन्ति न पण्डिताः एकमभ्यासि तत् सम्यक् उभयो विन्दते फलम् यत् साङ्ख्यै प्राप्यते तद्योगैरपि गम्यते एकम् साङ्ख्यम् च योगम् च व्यपश्यति स सन्न्यासस्तु महाबाहो दुःखमात्मो निरोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा न्नपि न लिद्यते नैव किञ्चित् करोमिति युक्तो मन्ये तत्त्ववित् पश्यन् शृण्वन् सृशन् जिहन् अशन् गच्छन् स्वपञ्चसन् तदपन् विसृजन् गृह्णन् उन्निषन्निषन्नपि इन्द्रियाणि द्रियात्तेषु वर्तन्ते इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गम् त्यक्त्वा करोति यः दिव्यतेन स पापेन कर्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गम् त्यक्त्वात्मशुद्धये युक्तकर्मफलम् त्यक्त्वा शान्तिमाप्नोति नैष्ठिके अयुक्तकामकारेण पदे सक्तो निपध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखम् वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वम् न, न, न कर्म च सृजति प्रभुः न कर्मफलसंयोगम् स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापम् न चैव सुकृतम् विभुः अज्ञानेनावृतम् ज्ञानम् तेन मुह्यन्ति जन्तवः ज्ञानेन ना तूतनज्ञानम् येषाम् नाशितमात्मनः ेषा मादित्यवज्ञानम् प्रकाशयसि तत्परम् तद्बुद्धयस्तदात्मानः तत तन्निष्ठा सत्परायणाः गच्छन्त्य पुनरावृत्तिम् ज्ञाननिर्धूतकल्मषाः ब्राह्मणे शुनिषैव श्वपाके च पण्डिता समदर्शिनः सदः येषां साम्येति सम्मनः निर्दोषम् हि समम् ब्रह्म तस्माद्रह्मणि स्थिताः न त्रौत्रियम् प्राप्य नोद्ये प्राप्य ुद्धिरसम्मूढः ब्रह्म विब्रह्मणि स्थितः बाह्यस्पर्शेष्व सत्तात्मा विधत्यात्मनि यत् सुखम् स ब्रह्मयोगयुक्तात्मा समक्षयुये दे, देहि संसमया दुःखयो न न्द कौण्डेय न ते रमले बुतः शक्नोति हैव यः सोढुम् प्राशरीरविमोक्षणा कामक्रोधोद्भवम् वेगम् स युक्तस सुखी नरः द्योतसुखोदरारामः प्रधान्तर्ज्योतिरेयः स योगि ब्रह्मनिर्वाण लभन्ते ब्रह्म निर्वाणम् ऋषयक्षीणकल्मषाः चिह्नश्च सर्वभूतहिते रसाः कामक्रोधवियुक्तानाम् यदि न्यजचेतसाम् अभितो ब्रह्मनिर्वाणम् वर्तते विदितात्मना मनोबुद्धिः मुनिर्मोक्षपरायणः विधतेच्छाभय क्रोधः सजामुक्त एव सः भोक्तारम् यज्ञतपसाम् सर्वलोकमहेश्वरम् सुदृढम् सर्वभूतानाम् ज्ञात्वा माम् भगद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे नाम पञ्चमोऽध्यायः